श्री आदित्यकवचम्। अस्य श्री आदित्यकवचस्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रीम्बेजं ह्रीं शक्तिः सुंकीलकं मम आदित्यप्रसाद सिद्ध्यर्थे जपे विनियोगः। जपाकुसुमशङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरर्वन्द्यं घृणभिः परिसेवितं ध्यायेत पठेत सुवर्णाभं सूर्यस्य कवचं मुदा घृणी पातु शिरोदेशे सूर्यं पातु ललाटकम् आदित्यो लोचने पातु श्रुते पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कंठं पातु विभावसुः स्कन्दो गृहपतिः पातु भुजो पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे मे पातु मार्तण्डो गुल्फो पातु तविशाम्पतिः पादो दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यं कवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासीत्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णं सुसुवर्णतोयं सुकुङ्कुमाभं सुकुशं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रीम्बेजं ह्रीं शक्तिः सुंकीलकं मम आदित्यप्रसाद सिद्ध्यर्थे जपे विनियोगः। जपाकुसुमशङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरर्वन्द्यं घृणभिः परिसेवितं ध्यायेत पठेत सुवर्णाभं सूर्यस्य कवचं मुदा घृणी पातु शिरोदेशे सूर्यं पातु ललाटकम् आदित्यो लोचने पातु श्रुते पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कंठं पातु विभावसुः स्कन्दो गृहपतिः पातु भुजो पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे मे पातु मार्तण्डो गुल्फो पातु तविशाम्पतिः पादो दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यं कवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासीत्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णं सुसुवर्णतोयं सुकुङ्कुमाभं सुकुशं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रीम्बेजं ह्रीं शक्तिः
जपाकुसुमशङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरर्वन्द्यं घृणभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा घृणी पातु शिरोदेशे सूर्यं पातु ललाटकम् आदित्यो लोचने पातु श्रुते पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्दो गृहपतिः पातु भुजो पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे मे पातु मार्तण्डो गुल्फो पातु तविशाम्पतिः पादो दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यं कवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासीत्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णं सुसुवर्णतोयं सुकुङ्कुमाभं सुकुशं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रीम्बेजं ळिमशक्तिः सुम्कीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः जपाकुसुमशङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरर्वन्द्यं घृणभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा घृणी पातु शिरोदेशे सूर्यं पातु ललाटकम् आदित्यो लोचने पातु श्रुते पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्दो गृहपतिः पातु भुजो पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे मे पातु मार्तण्डो गुल्फो पातु तविशाम्पतिः पादो दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यं कवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासीत्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णं सुसुवर्णतोयं सुकुङ्कुमाभं सुकुशं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रीम्बेजं ळिमशक्तिः सुम्कीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः जपाकुसुमशङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरर्वन्द्यं घृणभिः परिसेवितं
ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा घृणी पातु शिरोदेशे सूर्यं पातु ललाटकम् आदित्यो लोचने पातु श्रुते पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावशुः स्कन्दो गृहपतिः पातु भुजो पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे मे पातु मार्तण्डो गुल्फो पातु तविषाम्पतिः पादो दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यं कवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासीत्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णं सुसुवर्णतोयं सुकुङ्कुमाभं सुकुशं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रीम्बेजं ळिमशक्तिः सुकीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः जपाकुसुमशङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित् सर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरर्वन्द्यं घृणभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा घृणी पातु शिरोदेशे सूर्यं पातु ललाटकम् आदित्यो लोचने पातु श्रुते पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावशुः स्कन्दो गृहपतिः पातु भुजो पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे मे पातु मार्तण्डो गुल्फो पातु तविषाम्पतिः पादो दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यं कवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासीत्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णं सुसुवर्णतोयं सुकुङ्कुमाभं सुकुशं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रीम्बेजं ळिमशक्तिः सुकीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः जपाकुसुमशङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित् सर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरर्वन्द्यं घृणभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा घृणी पातु शिरोदेशे सूर्यं पातु ललाटकम् आदित्यो लोचने पातु श्रुते पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः
जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावशुः स्कन्दो गृहपतिः पातु भुजो पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे मे पातु मार्तण्डो गुल्फो पातु तविशाम्पतिः पादो दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यं कवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासीत्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णं सुसुवर्णतोयं सुकुङ्कुमाभं सुकुशं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रीम्बेजं ळिमशक्तिः सुंकीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः जपाकुसुमशङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरर्वन्द्यं घृणभिः परिसेवितं ध्यायेत पठेत सुवर्णाभं सूर्यस्य कवचं मुदा घृणी पातु शिरोदेशे सूर्यं पातु ललाटकम् आदित्यो लोचने पातु श्रुते पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावशुः स्कन्दो गृहपतिः पातु भुजो पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे मे पातु मार्तण्डो गुल्फो पातु तविशाम्पतिः पादो दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यं कवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासीत्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णं सुसुवर्णतोयं सुकुङ्कुमाभं सुकुशं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रीम्बेजं ळिमशक्तिः सुंकीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः जपाकुसुमशङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरर्वन्द्यं घृणभिः परिसेवितं ध्यायेत पठेत सुवर्णाभं सूर्यस्य कवचं मुदा घृणी पातु शिरोदेशे सूर्यं पातु ललाटकम् आदित्यो लोचने पातु श्रुते पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावशुः स्कन्दो गृहपतिः पातु भुजो पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी
उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे मे पातु मार्तंडो गुलफो पातु तविशाम्पतिः पादो दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यं कवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासीत्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णं सुसुवर्णतोयं सुकुङ्कुमाभं सुकुशं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रीम्बेजं ह्रीं सुम्कीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः जपाकुसुमशङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरर्वन्द्यं घृणभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा घृणी पातु शिरोदेशे सूर्यं पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्दो गृहपतिः पातु भुजो पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे मे पातु मार्तंडो गुलफो पातु तविशाम्पतिः पादो दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यं कवचं पुण्यमभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः संवत्सरमुपासीत्वा सम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय संरक्तचूर्णं सुसुवर्णतोयं सुकुङ्कुमाभं सुकुशं सुपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रीम्बेजं ह्रीं सुम्कीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः जपाकुसुमशङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरर्वन्द्यं घृणभिः परिसेवितं ध्यायेत् पठेत् सुवर्णाभं सूर्यस्य कवचं मुदा घृणी पातु शिरोदेशे सूर्यं पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानु मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्दो गृहपतिः पातु भुजो पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे मे पातु मार्तंडो गुलफो पातु तविशाम्पतिः पादो दिनमणिः पातु पातु
सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासीत्वा साम्राज्यपदवीं लभेत्। अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्। अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं। कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं। सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं। पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय। संरक्तचूर्णं सुसुवर्णतोयं सुकुङ्कुमाभं सुकुशं सुपुष्पं। प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। इति श्री आदित्यकवचम् श्री सूर्यार्पणमस्तु। ओम श्री भानुदेवाय नमः।